श्रीचन्द्रस्तोत्रम्। नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानामाप्यायनकरः सदा क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः। संवत्सराणां मासानां मृतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः। औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्र कृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम। नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानामाप्यायनकरः सदा क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः। संवत्सराणां मासानां मृतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः। औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्र कृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम। नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानामाप्यायनकरः सदा क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः। संवत्सराणां मासानां मृतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः। औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्र कृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम। नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानामाप्यायनकरः सदा क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः। संवत्सराणां मासानां मृतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः। औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्र कृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम। नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानामाप्यायनकरः सदा क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः।
संवत्सराणां मासानां मृतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्र कृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम। नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानां माप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः। संवत्सराणां मासानां मृतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्र कृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम। नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानां माप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः। संवत्सराणां मासानां मृतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्र कृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम। नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानां माप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः। संवत्सराणां मासानां मृतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्र कृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम। नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानां माप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः। संवत्सराणां मासानां मृतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः
न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति अहोरात्र कृतं पापं पठनादेव नश्यति द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानामाप्यायनकरः सदा क्षीरोद्भवाय देवाय नमः शङ्करशेखर युगानां युगकर्ता त्वं निशानाथो निशाकरः संवत्सराणां मासानां मृतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः औषधीपतये तुभ्यं रोहिणीपतये नमः इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति अहोरात्र कृतं पापं पठनादेव नश्यति द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानामाप्यायनकरः सदा क्षीरोद्भवाय देवाय नमः शङ्करशेखर युगानां युगकर्ता त्वं निशानाथो निशाकरः संवत्सराणां मासानां मृतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः औषधीपतये तुभ्यं रोहिणीपतये नमः इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति अहोरात्र कृतं पापं पठनादेव नश्यति द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानामाप्यायनकरः सदा क्षीरोद्भवाय देवाय नमः शङ्करशेखर युगानां युगकर्ता त्वं निशानाथो निशाकरः संवत्सराणां मासानां मृतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः औषधीपतये तुभ्यं रोहिणीपतये नमः इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति अहोरात्र कृतं पापं पठनादेव नश्यति द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानामाप्यायनकरः सदा क्षीरोद्भवाय देवाय नमः शङ्करशेखर युगानां युगकर्ता त्वं निशानाथो निशाकरः संवत्सराणां मासानां मृतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः औषधीपतये तुभ्यं रोहिणीपतये नमः इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति अहोरात्र कृतं पापं पठनादेव नश्यति द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय
शुक्लाम्बरधराय च त्वमेव सर्वलोकानामाप्यायनकरः सदा क्षीरोद्भवाय देवाय नमः शङ्करशेखर युगानां युगकर्ता त्वं निशानाथो निशाकरः संवत्सराणां मासानां मृतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः औषधीपतये तुभ्यं रोहिणीपतये नमः इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति अहोरात्र कृतं पापं पठनादेव नश्यति द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानामाप्यायनकरः सदा क्षीरोद्भवाय देवाय नमः शङ्करशेखर युगानां युगकर्ता त्वं निशानाथो निशाकरः संवत्सराणां मासानां मृतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः औषधीपतये तुभ्यं रोहिणीपतये नमः इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति अहोरात्र कृतं पापं पठनादेव नश्यति द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानामाप्यायनकरः सदा क्षीरोद्भवाय देवाय नमः शङ्करशेखर युगानां युगकर्ता त्वं निशानाथो निशाकरः संवत्सराणां मासानां मृतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः औषधीपतये तुभ्यं रोहिणीपतये नमः इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति अहोरात्र कृतं पापं पठनादेव नश्यति द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानामाप्यायनकरः सदा क्षीरोद्भवाय देवाय नमः शङ्करशेखर युगानां युगकर्ता त्वं निशानाथो निशाकरः संवत्सराणां मासानां मृतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः औषधीपतये तुभ्यं रोहिणीपतये नमः इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति अहोरात्र कृतं पापं पठनादेव नश्यति द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानामाप्यायनकरः सदा क्षीरोद्भवाय देवाय नमः शङ्करशेखर युगानां युगकर्ता त्वं निशानाथो निशाकरः संवत्सराणां मासानां मृतूनां तु तथैव च
ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रो बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्र कृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम। नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानामाप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर युगानां युगकर्ता त्वं निशानाथो निशाकरः। संवत्सराणां मासानां मृतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रो बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्र कृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम। नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानामाप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर युगानां युगकर्ता त्वं निशानाथो निशाकरः। संवत्सराणां मासानां मृतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रो बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्र कृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम। नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानामाप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर युगानां युगकर्ता त्वं निशानाथो निशाकरः। संवत्सराणां मासानां मृतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रो बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्र कृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम। इति श्री चन्द्रस्तोत्रं सम्पूर्णम्।